इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य देशं वातावरणज्ञान सज्जं राष्ट्रं कर्तुं मिशन मौसम इत्यस्य शुभारम्भं कृतवान्। प्रधानमन्त्रिणा नरेन्द्र मोदिना राष्ट्रिय हरिद्रा संघस्य सुस्थापनाम् अभिलक्ष्य उक्तं यत् सूचनेयं भारतस्य श्रमजीविभ्यः कृषकेभ्यः सुखकरा अस्ति। विदेशमन्त्री डॉ जयशंकरः स्पेन देशे भारतीय प्रवासिनः सम्बोधयन् उक्तवान् यत् भारतं सर्वदा आह्वान समये विश्वस्य सहायकत्वेन स्थितं वर्तते। मकर संक्रांति, पोंगल, बिहु, उत्तरायणादीनि पर्वाणि अद्य आराष्ट्रे सोत्साहं परिपाल्यमानानि सन्ति। अपि च खो खो विश्वचषकस्य उद्घाटनद्वन्द्वे अद्य भारतीय महिलादलं दक्षिण कोरियादलं विरुध्य क्रीडिष्यति। तत्रैव पुरुषदलस्य स्पर्धा ब्राजील दलेन समं भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य देशे वातावरण ज्ञान सज्जं राष्ट्रं कर्तुं मिशन मौसम इत्यस्य शुभारम्भं कृतवान्। नवदिल्ली नगरस्य भरतमण्डपे भारतस्य वातावरण विभागस्य सार्धैकशततमस्य स्थापना दिवसस्य उत्सवस्य समये एतद् विमोचनं जातम्। अस्मिन्नवसरे प्रधानमन्त्रिणा उक्तं यत् मिशन मौसम इति भारतस्य स्थायित्वं भविष्यते च सज्जं राष्ट्रं निर्मातुं प्रतिबद्धतायाः प्रमाणभूतमस्ति। श्रीमोदी भारतीय ऋतुविज्ञान विभागस्य सार्धैकशत वर्षीय यात्रायाः प्रशंसाम् अकरोत्। अयं कश्चन देशे आधुनिक विज्ञानस्य प्रौद्योगिक्याः च गौरवपूर्णः अध्यायः अस्ति इति सः वर्णितवान्। सः प्रकाशितवान् यत् IMD इति न केवलं कोटिशः भारतीयानां सेवां करोति, अपितु भारतस्य वैज्ञानिक प्रगतेः प्रतीकभूतत्वेनापि वर्तते। प्रधानमंत्री ने इन 150 वर्षों में न केवल करोड़ों भारतीयों की सेवा की है, बल्कि भारत की वैज्ञानिक यात्रा का भी प्रतीक बना है। इन उपलब्धियों पर आज डाक टिकट और विशेष कॉइन भी रिलीज किया गया है। 2047 में जब देश आजादी के 100 साल मनाएगा, तब भारतीय मौसम विभाग का स्वरूप क्या होगा, इसके लिए विजन डॉक्यूमेंट भी जारी हुआ है। प्रधानमन्त्रिणा श्रीमोदिना प्रकाशितं यत् सर्वस्य कृते पूर्वसञ्चेतना इति उपक्रमः अधुना 90% जनसंख्यां व्याप्नोति। सः अवदत् यत् कोऽपि गतदिनानाम् आगामि 10 दिनानां च वातावरणसूचनाः कदापि प्राप्तुं शक्नोति। तेन प्रतिपादितं यत् एतद्द्वारा वास्तविकसमये अद्यतनीकरणेन सुरक्षा वर्धते। कृषि, नील अर्थव्यवस्थेत्यादीनां क्षेत्राणां सुदृढीकरणं च भवति। सः अवदत् यत् प्राकृतिक विपदां प्रभावं न्यूनीकर्तुं ऋतुविज्ञानस्य कार्यक्षमता इतोपि वर्धयितव्या। भारतस्य ऋतुविज्ञान विभागस्य उन्नतिभिः तस्य आपदा प्रबन्धन क्षमता सुदृढा सञ्जाता अस्ति, यद्द्वारा सम्पूर्ण विश्वस्य लाभः सञ्जायते। तेनोक्तं यत् भारतस्य फ्लैश फ्लड गाइडेंस इति प्रणाली नेपाल, भूटान, बांग्लादेश, श्रीलंका देशेभ्यः सूचनां प्रददाति। विश्वबन्धुरूपेण भारतं प्राकृतिक विपदां समये अन्यदेशानां साहाय्यार्थं सर्वदा प्रथमं तिष्ठति। विश्वसेवायां सुरक्षायां च भारतं महत्वपूर्णां भूमिकां निर्वहति इति सः विश्वासं प्रकटितवान्। आयोजनं सम्बोधयन् केन्द्रीय पृथिवी विज्ञान राज्यमन्त्री डॉ जितेन्द्र सिंहः भारतस्य वातावरण पूर्व सूचना क्षमतायां महत्वपूर्ण प्रगतेः उपरि बलं दत्तवान्। सः अवदत् यत् विगत दशके पूर्वानुमानेषु 50% परिष्कारः जातोऽस्ति। In the last 10 years, there has been a 50% rise in the accuracy of weather forecast. सन 2014 के बाद प्रधानमंत्री श्री नरेंद्र मोदी जी के नेतृत्व में एक सिनर्जाइज्ड इकोसिस्टम विकसित किया गया. Our installations today are no longer confined only to the IMD centers. We have installations in the space, installations in the sea, installations on the land. अपने में एक अद्भुत initiative मिशन मौसम aims to create
A weather-ready India means India ready to face any weather change or challenge, foreseen or unforeseen. अस्मिन् अवसरे प्रधानमन्त्री IMD इत्यस्य सार्धैकशतीमहोत्सवस्य स्मारकमुद्रां विमोचितवान्। सः वातावरणस्य तन्यतायाः परिवर्तनस्य अनुकूलनस्य च कृते IMD विजन 2047 इति प्रतिवेदनम् अपि प्रकाशितवान्। अस्मिन् वातावरण पूर्वसूचना, वातावरण प्रबन्धनं, वातावरण परिवर्तन निवारणं च इत्येताः नैकाः योजनाः सन्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना राष्ट्रिय हरिद्रा संघस्य सुस्थापनाम् अभिलक्ष्य प्रसन्नता प्रकटिता। एकस्मिन् सामाजिक प्रसार सन्देशे तेनोक्तं यत् सूचनेयं भारतस्य श्रमजीविभ्यः कृषकेभ्यः सुखकरा अस्तीति। विदेशमन्त्री डॉक्टर जयशंकरः स्पेन देशे भारतीय प्रवासिनः सम्बोधयन् उक्तवान् यत् सः वैश्विक मञ्चे सबका साथ सबका विकास सबका विश्व चेति भारतस्य उद्घोषं बलपूर्वकं वदतीति। अद्यत्वे अत्यल्पाः एव देशाः सन्ति ये रूस यूक्रेनयोः सह अथवा इस्राएल ईरान देशयोः सह वार्तालापं कर्तुं शक्नुवन्ति इति तेन उदीरितम्। प्रधानमन्त्री मोदी उभयम् अपि कर्तुं समर्थः अस्ति। तथैव अल्पाः एव देशाः एकत्रैव क्वाड ब्रिक्स इत्येतयोः सदस्याः भवितुम् अर्हन्तीति। एतत् किञ्चित् अतीव अद्वितीयमस्ति। अद्यत्वे यदि जगत् पश्यन्ति तर्हि अतीव ध्रुवीकृतः संसारोऽयं वर्तते। एतादृशे परिदृश्ये भारतं सबका साथ सबका विकास सबका विश्व चेति ध्येयं जगति नेतुं समर्थः देशः अस्ति। डॉक्टर जयशंकरः भारत स्पेन सम्बन्धयोः विषये अपि आशां प्रकटितवान् यत् द्वयोः राष्ट्रयोः मध्ये सम्बन्धाः महदुन्नताः भवितुं प्रवृत्ताः सन्ति। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। मकर संक्रांति, पोंगल, बिहु, उत्तरायणादीनि पर्वाणि अद्य आराष्ट्रे सोत्साहं परिमाल्यमानानि सन्ति। कृषक कर्मनिरतानां शस्योच्छेदनेन सह ऐक्यभावस्य अयं मकर संक्रांति उत्सवः गंगा यमुनादिषु पवित्र नदीषु अवगाहनेन समं श्रद्धाभावपूर्वकं परिपाल्यते। तमिलनाडु राज्ये पोंगल पर्वणः परिपालनम् अपि उत्साहस्य उन्नतमां स्थितिम् अभिस्पृशति। परिजनाः पारम्परिकाणि मिष्टान्नानि निर्मीय मृण्मयानि पात्राणि आभूष्य भगवन्तं भास्करं पोंगलं समर्प्य स्वकीयां कार्तज्ञभावनां च प्रकटयन्ति। असम राज्ये च बिहु अथवा भोगाली बिहु अत्युत्साहेन परिपाल्यते। तत्रैव पश्चिम भारतीय क्षेत्रेषु विशेषतो गुजरात राज्ये च उत्तरायण पर्व समग्रं खङ्क्षेत्रं करगदादि निर्मितैः चित्रविचित्रैः पतङ्गैः आवृत्य परिपाल्यते। एतैः उत्सवैः सम्पूर्णे राष्ट्रे प्रकृतिं प्रति आभारभारभरितभावाः प्रकट्यन्ते। अवसरेऽस्मिन् राष्ट्रपतिना, उपराष्ट्रपतिना, प्रधानमन्त्रिणा च सर्वेभ्यः देशवासिभ्यः मकर संक्रान्तेः, पोंगलस्य, बिहोः, उत्तरायणस्य च शुभकामनाः सन्ति प्रदत्ताः। सार्धत्रिकोटितोप्यधिकजनैः अद्य मकर संक्रान्त्यवसरे महाकुम्भे त्रिवेण्याम् अमृतस्नानं कृतम्। सर्वाः अपि परम्पराः सम्यक् प्रकारेण परिपाल्यमानाः सन्ति। कोटिशः श्रद्धालवः साधवश्च अमृतस्नानस्य पुण्यं समर्जयन्तः सन्ति। पवित्र अमृतस्नानान्तरं श्रद्धालवः घट्टेषु अभ्यर्चना पुरस्सरं स्वकीयाः परम्पराः परिपालयन्तश्च सन्ति। सशस्त्र सेना दिवसावसरे प्रधानमन्त्रिणा नरेन्द्रमोदिना राष्ट्रस्य प्राक्तन सैनिकान् प्रति आभारपूर्णभावाः प्रकटिताः। एकस्मिन् सामाजिक प्रसारतन्त्रजाले प्रसारिते सन्देशे प्रधानमन्त्रिणा वीरबलिं प्राप्तेभ्यः सैनिकेभ्यः श्रद्धासुमनानि समर्पितानि। अद्य सायं नवदिल्ली नगरस्य इंदिरा गांधी इंडोर क्रीडाङ्गणे खो खो विश्वचषकस्य उद्घाटनद्वन्द्वे भारतीय महिलादलं दक्षिण कोरिया दलं विरुध्य क्रीडिष्यति। प्रियंका इंगल इत्यस्याः नेतृत्वे भारतीय दलस्य मुख्यम् उद्देश्यं विजयेन समं स्वाभियानस्य शुभारम्भो भवेदिति भविष्यति। तदनन्तरं भारतीय पुरुषदलस्य ब्राजीलं विरुध्य स्पर्धा भविष्यति इति वार्ताः।